ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यवपुतोदगिषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः यातयुषः शिवतमा शिवम् बभूवते धनुः शिवा शरव्या यातपतया नो रुद्रमृडया याते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुभाषन्तमया गिरिशन्ताभिजाकशीः यामिषम् गिरिशन्तहस्ते विभक्ष्यस्तवे शिवाङ्गिरित्रताम् कुरु माहि पुंसेः पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाक्षा वदामसि यथा नः सर्वमिज्जगतयक्ष्मगुम् सुमना असत् अध्यवोचदधिभक्ता प्रथमो दैव्योऽभिषत् अधीगश्च सर्वान् जम्भजम् सर्वाश्च यातु धान्यः असौजस्ताम्रो अरुण उत बभ्रः सुमङ्गलः ये चेमागुम् रुद्र अभितो दिक्षु श्रुताः सहस्रसो मीशागुम्भेडयीमहे असौयो वसर्पतिनीलग्रीवो विलोहितः उतैनम् गोप अदृशन्नदृशन्नुतहार्यः उतैनम् विश्वभूतानि सदृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेघुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करम् नमः प्रमुञ्च धन्वनस्त्वमुभयोराग्नियोज्या याश्च देहस्तगिषवः पराता भगवो वप अपतर्त्य धनस्त्वगुम् सहस्राक्षसते शुभे निशील्य शल्यानाम् मुखा शिवो नः सुमना भव विर्जन्धनः कपर्धिनो विशल्यो वानवागुम् उत अनेशन्नस्येषव आहुरस्य रिषङ्गधिः याते हेतुर्मेषुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानातदाय धृष्णवे उभाभ्यामुदते नमो बाहुभ्याम् तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो जयिषुधिस्तबाले अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्जपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः स्वस्मिञ्जराय त्विषीमते पथीनाम् पतये नमो नमो बभ्रुषाय विव्याधिनेन्द्राणाम् पतये नमो नमो हरिकेशायोपवीदिने पुष्टानाम् पतये नमो नमो भवस्य हेति जगताम् पतये नमो नमो रुद्राय विने क्षेत्राणाम् पतये नमो नमः सूताय हन्त्याय वनानाम् पतये नमो नमो रोहिताय स्थपतये वृक्षाणाम् पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनाम् पतये नमो नमः उच्चे घोषाय क्रन्दयते बद्धीनाम् पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनाम् पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनाम् पतये नमो नमः प्रभुभाय निषङ्गिने स्तेनानाम् पतये नमो नमो निषङ्गिन इडुधिमते रुस्तराणाम् पतये नमो नमो वञ्चते परिवञ्चते स्थायूनाम् पतये नमो